नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् 21 सर्गः। करसन्दुक्षणम्। स पुनः पतितां दृष्ट्वा क्रोधाच्छूर्पणखां करः उवाच व्यक्तया वाचा तामनर्थार्थमागतां मया द्वितानीं शूरास्ते राक्षसा रुधिराशनाः त्वत्प्रियार्थं विनिर्दिष्टाः किमर्थं रुध्यते पुनः भक्ता चैवानुरक्ता च हिता च मम नित्यशः ज्ञन्तोऽपि न निहन्तव्यां न कुर्युर्वचो मम किमेतत् श्रोतुमिच्छामि कारणं यत्कृते पुनः हानातेति विनर्दन्ति सर्पवल्लुटशिक्षितौ अनाथवद्विलपसि नाते तु मयि संस्थिते उत्तिष्ठोत्तिष्ठ मा वैशीः वैक्लव्यं त्यज्यतामिह इत्येवमुक्त्वा दुर्दर्शा करेण परिसान्त्विता विमृज्य नयने सास्रे करं भ्रातरमब्रवीत् अस्मीदानीमहं प्राप्तां हृतश्रवणनासिकां शोणितौकपरिक्लिन्ना त्वया च परिसान्त्वितां प्रेषिता च त्वया वीर राक्षसास्ते 14 निहन्तुं राघवं क्रोधात् मत्प्रियार्थं स लक्ष्मणं ते तु रामेण सामर्शाः शूलपट्टिशपाणयः समरे निहता सर्वे सायकैर्मर्मभेदिभिः तान् दृष्ट्वा पतितान् भूमौ क्षणेनैव महाबलान् रामस्य च महत्कर्म महान्स्त्रासोऽभवन् मम अहमस्मि समुद्विग्ना विषण्णा च निशाचर शरणं त्वां पुनः प्राप्तां सर्वतो भयदर्शिनी विषादनग्रात्युषिते परित्रासोर्मिमालिनी किं मां न त्रायसे मग्नां विपुले शोकसागरे एते च निहता भूमौ रामेण निशितैः शरैः येऽपि मे पदवीं प्राप्ताः राक्षसा पिशिताशनाः मयि ते यद्यनुक्रोशः यदि रक्षसु तेषु च रामेण यदि ते शक्तिः तेजो वास्ति निशाचर दण्डकारण्यनिलयं जहि राक्षसकण्टकम् यति रामं ममामित्रं न त्वमत्यवदिष्यसि तव चैवाग्रतप्राणान् त्यक्ष्यामि निरपत्रपाम् बुद्ध्याहम् अनुपश्यामि न त्वं रामस्य संयुगे स्थातुं प्रतिमुखे शक्तः सबलोऽपि महारणे शूरमानीन शूरस्त्वं मिथ्यारोपितविक्रमः मानुषौ यौ न शक्नोषि हन्तुं तौ रामलक्ष्मणौ रामेण यदि ते शक्तिः तेजो वास्ति निशाचरं दण्डकारण्यनिलयं जहितं कुलपांसन निस्सत्त्वस्याल्पवीर्यस्य वासस्ते कीदृशस्त्विह अपयाहि जनस्थानाद् त्वरितः सह बान्धवः रामतेजोभिभूतो हि त्वं क्षिप्रं विनशिष्यसि सहि तेजः समायुक्तः रामो दशरथात्मजः भ्राता चास्य महावीर्यः येन चास्मि विरूपिता एवं विलप्य बहुशः राक्षसी प्रदरोदरी कराभ्यामुदरं हत्वा रुरोध प्रशदुःखिताम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये 24 सहस्रिकायां संहितायाम् आरण्यकाण्डे करसन्दुक्षणं नाम 21 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि
तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।